आज के वीडियो में हम इंद्र द्वारा रचित माँ लक्ष्मी जी का स्तोत्र प्रस्तुत करने जा रहे हैं। आइए पाठ शुरू करते हैं। श्री लक्ष्मी स्तोत्रम। श्री गणेशाय नमः। ध्यानम सहस्रदल पद्मस्थ कर्णिकावासिनीं परां शरत्पावर्णकोटीन्दु प्रभामुष्टिकरां परां स्वतेजसां प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सतीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां सर्वसम्पत्प्रदात्रीं च महालक्ष्मीं भजे शुभां। पुरन्दर उवाच। ॐ कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्थायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः। शन्याधिष्ठादेव्यै च सस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिसा गवां माता दक्षिणा यज्ञकामनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं चाहविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वे भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः मातृहीनस्ननान्धस्तु स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितं सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितं प्रभावान् च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च इत्युक्त्वा च महेन्द्रश्च सर्वैः सुरगणैः सह प्रणमाम साश्रुनेत्रो मूर्धना चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि यजुदैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद देवी ययो यै हरेः क्रोडं दृष्टा क्षीरोदसायिनः
ययतुश्चय्य स्वगृहं ब्रह्मेशानी च नारद दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणाम् सहस्रदलपद्मस्थकर्णिकावासिनीं परां शरत्पावर्णकोटीन्दुप्रभामुष्टिकरां परां स्वतेजसां प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सतीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां सर्वसम्पत्प्रदात्रीं च महालक्ष्मीं भजे शुभां पुरन्दर उवाच ॐ कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्थायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः शन्याधिष्ठादेव्यै च सस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिसा गवां माता दक्षिणा यज्ञकामनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वञ्चाहविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वे भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः मातृहीनस्ननान्धस्तु स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितं सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितं प्रभावान् च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमैव च इत्युक्त्वा च महेन्द्रश्च सर्वैः सुरगणैः सह प्रणमाम साश्रुनेत्रो मूर्धना चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां
केशवाय ददा लक्ष्मीः सन्तुष्टासुरसंसदि यजुदैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद देवी ययो यै हरेः क्रोडं दृष्टा क्षीरोदशायिनः ययतुश्चय्य स्वगृहं ब्रह्मेशानी च नारद दत्त्वा सुभाषिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणाम् सहस्रदलपद्मस्थकर्णिकावासिनीं परां शरत्पावर्णकोटीन्दुप्रभामुष्टिकरां परां स्वतेजसां प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सतीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां सर्वसम्पत्प्रदात्रीं च महालक्ष्मीं भजे शुभां पुरन्दर उवाच ॐ कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्थायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः शन्याधिष्ठादेव्यै च सस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिसा गवां माता दक्षिणा यज्ञकामनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वञ्चाहविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वे भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाप्यो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः मातृहीनस्ननान्धस्तु स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितं सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितं प्रभावान् च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमैव च इत्युक्त्वा च महेन्द्रश्च सर्वैः सुरगणैः सह प्रणमाम साश्रुनेत्रो मूर्धना चैव पुनः पुनः
ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः। सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां। केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि। यजुदैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद। देवी ययो यै हरेः क्रोडं दृष्टा क्षीरोदशायिनः। ययतुश्चय्य स्वगृहं ब्रह्मेशानी च नारद। दत्त्वा सुभाषिषं तौ च देवेभ्यः प्रीतिपूर्वकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः। पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणाम्। सहस्रदलपद्मस्था कर्णिकावासिनीं परां। शरत्पावर्णकोटीन्दुप्रभामुष्टिकरां परां। स्वतेजसां प्रज्वलन्तीं सुखदृश्यां मनोहरां। प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सतीं। रत्नभूषणभूषाढ्यां शोभितां पीतवाससा। ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां। सर्वसम्पत्प्रदात्रीं च महालक्ष्मीं भजे शुभां। पुरन्दर उवाच ॐ कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्थायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने। सम्पत्त्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः। शन्याधिष्ठादेव्यै च सस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे। स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नपालये। गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता। सुरभिषा गवां माता दक्षिणा यज्ञकामनी। अदितिर्देवमाता त्वं कमला कमलालये। स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा। शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसावर्जिता च वरदा च शुभानना। परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। यया विना जगत्सर्वे भस्मीभूतमसारकम्। जीवन्मृतं च विश्वं च शवतुल्यं यया विना। सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी। यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा। त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। यथा माता स्तनान्धानां शिशूनां शैशवे सदा। तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः। मातृहीनस्ननान्धस्तु स चेज्जीवति दैवतः। त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके। वैरिग्रस्तं च विषयं देहि मह्यं सनातनी। वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुकाः। सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्ति देहि धनं देहि यशो मह्यं च देहि वै। कामं देहि मतिं देहि भोगान् देहि हरिप्रिये। ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितं। प्रभावां च प्रतापं च सर्वाधिकारमेव च।
जयं पराक्रमं युद्धे परमैश्वर्यमैव च इत्युक्त्वा च महेन्द्रश्च सर्वैः सुरगणैः सह प्रणमामसाश्रुनेत्रो मूर्धना चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि ययुदैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद देवी ययो यै हरेः क्रोडं दृष्टा क्षीरोदशायिनः ययतुश्चय्य स्वगृहं ब्रह्मेशानी च नारद दत्त्वा सुभाषिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणां सहस्रदलपद्मस्थ कर्णिकावासिनीं परां शरत्पावर्णकोटीन्दुप्रभामुष्टिकरां परां स्वतेजसां प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सतीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां सर्वसम्पत्प्रदात्रीं च महालक्ष्मीं भजे शुभां पुरन्दर उवाच ॐ कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्थायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः शन्याधिष्ठादेव्यै च सस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिसा गवां माता दक्षिणा यज्ञकामनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वञ्चाहविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वे भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः मातृहीनस्ननान्धस्तु स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितं सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै
कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितं प्रभावां च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च इत्युक्त्वा च महेन्द्रश्च सर्वैः सुरगणैः सह प्रणमाम साश्रुनेत्रो मूर्धना चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि यजुदैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद देवी ययो यै हरेः क्रोडं दृष्टा क्षीरोदशायिनः ययतुश्चय्य स्वगृहं ब्रह्मेशानी च नारद दत्त्वा सुभाषिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणां सहस्रदलपद्मस्थ कर्णिकावासिनीं परां शरत्पावर्णकोटीन्दुप्रभामुष्टिकरां परां स्वतेजसां प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सतीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां सर्वसम्पत्प्रदात्रीं च महालक्ष्मीं भजे शुभां पुरन्दर उवाच ॐ कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्थायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः शन्याधिष्ठादेव्यै च सस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिसा गवां माता दक्षिणा यज्ञकामनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं चाहविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वे भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः मातृहीनस्ननान्धस्तु स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुकाः
सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्ति देहि धनं देहि यशो मह्यं च देहि वै। कामं देहि मतिं देहि भोगान् देहि हरिप्रिये। ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितं। प्रभावां च प्रतापं च सर्वाधिकारमेव च। जयं पराक्रमं युद्धे परमैश्वर्यमैव च। इत्युक्त्वा च महेन्द्रश्च सर्वैः सुरगणैः सह प्रणमाम साश्रुनेत्रो मूर्धना चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः। सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां। केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि। यजुदैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद। देवी ययो यै हरेः क्रोडं दृष्टा क्षीरोदशायिनः। ययतुश्चय्य स्वगृहं ब्रह्मेशानी च नारद। दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः। पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणां। सहस्रदलपद्मस्थ कर्णिकावासिनीं परां। शरत्पावर्णकोटीन्दुप्रभामुष्टिकरां परां। स्वतेजसां प्रज्वलन्तीं सुखदृश्यां मनोहरां। प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सतीं। रत्नभूषणभूषाढ्यां शोभितां पीतवाससा। ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां। सर्वसम्पत्प्रदात्रीं च महालक्ष्मीं भजे शुभां। पुरन्दर उवाच ॐ कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्थायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने। सम्पत्त्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः। शन्याधिष्ठादेव्यै च सस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे। स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नपालये। गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता। सुरभिसा गवां माता दक्षिणा यज्ञकामनी। अदितिर्देवमाता त्वं कमला कमलालये। स्वाहा त्वं चाहविर्दाने कव्यदाने स्वधा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा। शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसावर्जिता च वरदा च शुभानना। परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। यया विना जगत्सर्वे भस्मीभूतमसारकं। जीवन्मृतं च विश्वं च शवतुल्यं यया विना। सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी। यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा। त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। यथा माता स्तनान्धानां शिशूनां शैशवे सदा। तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः। मातृहीनस्ननान्धस्तु स चेज्जीवति दैवतः। त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्।
सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके। वैरिग्रस्तञ्च विषयं देहि मह्यं सनातनी। वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्ति देहि धनं देहि यशो मह्यं च देहि वै। कामं देहि मतिं देहि भोगान् देहि हरिप्रिये। ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितं। प्रभावां च प्रतापं च सर्वाधिकारमेव च। जयं पराक्रमं युद्धे परमैश्वर्यमेव च। इत्युक्त्वा च महेन्द्रश्च सर्वैः सुरगणैः सह प्रणमाम साश्रुनेत्रो मूर्धना चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः। सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां। केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि। यजुदैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद। देवी ययो यै हरेः क्रोडं दृष्टा क्षीरोदशायिनः। ययतुश्चय्य स्वगृहं ब्रह्मेशानी च नारद। दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः। पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणां। सहस्रदलपद्मस्थकर्णिकावासिनीं परां। शरत्पावर्णकोटीन्दुप्रभामुष्टिकरां परां। स्वतेजसां प्रज्वलन्तीं सुखदृश्यां मनोहरां। प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सतीं। रत्नभूषणभूषाढ्यां शोभितां पीतवाससा। ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां। सर्वसम्पत्प्रदात्रीं च महालक्ष्मीं भजे शुभां। पुरन्दर उवाच ॐ कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्थायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने। सम्पत्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः। शन्याधिष्ठादेव्यै च सस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे। स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नपालये। गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता। सुरभिसा गवां माता दक्षिणा यज्ञकामनी। अदितिर्देवमाता त्वं कमला कमलालये। स्वाहा त्वं चाहविर्दाने कव्यदाने स्वधा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा। शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसावर्जिता च वरदा च शुभानना। परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। यया विना जगत्सर्वे भस्मीभूतमसारकम्। जीवन्मृतं च विश्वं च शवतुल्यं यया विना। सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी। यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा। त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। यथा माता स्तनान्धानां शिशूनां शैशवे सदा।
तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः। मातृहीनस्ननान्धस्तु स चेज्जीवति दैवतः। त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके। वैरिग्रस्तं च विषयं देहि मह्यं सनातनी। वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुकाः। सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्ति देहि धनं देहि यशो मह्यं च देहि वै। कामं देहि मतिं देहि भोगान् देहि हरिप्रिये। ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितं। प्रभावां च प्रतापं च सर्वाधिकारमेव च। जयं पराक्रमं युद्धे परमैश्वर्यमैव च। इत्युक्त्वा च महेन्द्रश्च सर्वैः सुरगणैः सह प्रणमाम साश्रुनेत्रो मूर्धना चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः। सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां। केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि। यजुदैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद। देवी ययो यै हरेः क्रोडं दृष्टा क्षीरोदशायिनः। ययतुश्चय्य स्वगृहं ब्रह्मेशानी च नारद। दत्त्वा सुभाषिषं तौ च देवेभ्यः प्रीतिपूर्वकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः। पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणां। सहस्रदलपद्मस्थकर्णिकावासिनीं परां। शरत्पावर्णकोटीन्दुप्रभामुष्टिकरां परां। स्वतेजसां प्रज्वलन्तीं सुखदृश्यां मनोहरां। प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सतीं। रत्नभूषणभूषाढ्यां शोभितां पीतवाससा। ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां। सर्वसम्पत्प्रदात्रीं च महालक्ष्मीं भजे शुभां। पुरन्दर उवाच ॐ कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्थायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः। कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने। सम्पत्त्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः। शन्याधिष्ठादेव्यै च सस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे। स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नपालये। गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता। सुरभिषा गवां माता दक्षिणा यज्ञकामनी। अदितिर्देवमाता त्वं कमला कमलालये। स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा। शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसावर्जिता च वरदा च शुभानना। परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। यया विना जगत्सर्वे भस्मीभूतमसारकम्। जीवन्मृतं च विश्वं च शवतुल्यं यया विना। सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी। यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा।
त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः धर्मार्थकाममोक्षाणां त्वञ्च कारणरूपिणी यथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः मातृहीनस्ननान्धस्तु स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितं सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितं प्रभावां च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमैव च इत्युक्त्वा च महेन्द्रश्च सर्वैः सुरगणैः सह प्रणमामसाश्रुनेत्रो मूर्धना चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि यजुदैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद देवी ययो यै हरेः क्रोडं दृष्टा क्षीरोदशायिनः ययतुश्चय्य स्वगृहं ब्रह्मेशानी च नारद दत्त्वा सुभाषिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणां सहस्रदलपद्मस्थकर्णिकावासिनीं परां शरत्पावर्णकोटीन्दुप्रभामुष्टिकरां परां स्वतेजसां प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सतीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां सर्वसम्पत्प्रदात्रीं च महालक्ष्मीं भजे शुभां पुरन्दर उवाच ॐ कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्थायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः शन्याधिष्ठादेव्यै च सस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिषा गवां माता दक्षिणा यज्ञकामनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वे भस्मीभूतमसारकं
जीवन्मृतं च विश्वं च सवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः मातृहीनस्ननान्धस्तु स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितं सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितं प्रभावां च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमैव च इत्युक्त्वा च महेन्द्रश्च सर्वैः सुरगणैः सह प्रणमामसाश्रुनेत्रो मूर्धना चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि यजुदैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद देवी ययो यै हरेः क्रोडं दृष्टा क्षीरोदशायिनः ययतुश्चय्य स्वगृहं ब्रह्मेशानी च नारद दत्त्वा सुभाषिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणां सहस्रदलपद्मस्थकर्णिकावासिनीं परां शरत्पावर्णकोटीन्दुप्रभामुष्टिकरां परां स्वतेजसां प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सतीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां सर्वसम्पत्प्रदात्रीं च महालक्ष्मीं भजे शुभां पुरन्दर उवाच ॐ कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्थायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः शन्याधिष्ठादेव्यै च सस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिषा गवां माता दक्षिणा यज्ञकामनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं चाहविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा
क्रोधहिंसा वर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वे भस्मीभूतमसारकम् जीवन्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपताः मातृहीन स्ननान्धस्तु स चेज्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितं सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुकाः सर्वसम्पद्विहीनाश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितं प्रभावां च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च इत्युक्त्वा च महेन्द्रश्च सर्वैः सुरगणैः सह प्रणमामसाश्रुनेत्रो मूर्धना चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टा सुरसंसदि यजुदैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद देवी ययो यै हरेः क्रोडं दृष्टा क्षीरोदशायिनः ययतुश्चय्य स्वगृहं ब्रह्मेशानी च नारद दत्त्वा सुभाषिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणां सिद्धस्तोत्रं यदि पठेन्मासमेकं च संयतः महासुखे च राजेन्द्रो भविष्यति न संशयः महासुखे च राजेन्द्रो भविष्यति न संशयः इति श्री इन्द्रकृतं लक्ष्मीस्तोत्रं सम्पूर्णम्।